यस्या भवद्भक्तजनार्तिहन्तुः पितृत्वमन्येष्वविचार्यतूर्णम् स्तम्भेऽवतारस्तमनन्यलभ्यं लक्ष्मीनृसिंहं शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्ये निरवध्यानां निषद्यां गुणसम्पदां शरणं भवभीतानां षटकोपमुनीश्वरम्। சீரொன்னுதூப்புல் திருவேங்கடமுடையான் ஆரொன்றச் சொன்ன பழமொழியுள் ஓரொன்றுதானே யமையாதோ தாரணியில் வாழ்வார்க்கு வானேரப் போமளவும் வாழ்வு. குருப்யஸ்தத்குருப்யஸ்ச நமோ வாகவதீமஹே வ்ருணீமஹே ச தத்ராத்யௌ தம்பதி ஜகதாம் பதி. குருப்யஸ்தத்குருப்யஸ்ச நமோ வாகவதீமஹே वृणीमहे च तत्राद्यौ दम्पती जगतां पति. एते मह्यमपोढमन्मतशरोन्माथाय नाथादयः त्रय्यन्तः प्रतिनन्दनीय विविधो दन्ताः स्वदन्तामिह. श्रद्धातव्यशरण्यदम्पतिदया दिव्यापगाव्यापकाः स्पर्धा विप्लव विप्रलम्भ पदवी वैदेशिका देशिकाः. हृद्या हृत्पद्मसिंहासनरसिक हयग्रीव हेशोर्मिघोष क्षिप्त प्रत्यर्थिदृक्तिर्जयति बहुगुणा पङ्क्तिरस्मद्गुरूणाम्. दिक्सौधाबद्ध चैत्रध्वजपटपवनस्फाति निर्धूत तत्तत् सिद्धान्तस्तोमतोलस्तबगविगमनव्यक्त सद्वर्तनीका. भगवत्तप्रतितामनघाम् आचार्य सन्ततिं वन्दे मनसि मम यत्प्रसादात् वसति रहस्यत्रयस्य सारोऽयम्. कर्म ब्रह्मात्मके शास्त्रे कौतस्कुतनिवर्तकान् वन्दे हस्तिगिरीशस्य वीतिशोधक किङ्करान्. मणिवर इव सौरेर्नित्यहृद्योऽपि जीवः कलुषमतिरविन्दन् किङ्करत्वाधिराज्यम्. विधिपरिणतिभेदाद्वीक्षितस्तेन काले गुरुपरिषदुपघ्यम् प्राप्य गोपायति स्वम्. कर्मा विद्यातिचक्रे प्रतिपुरुषमिहानादिचित्रप्रवाहे तत्तत्काले विपक्तिर्भवति हि विविधा सर्वसिद्धान्तसिद्धा. तल्लब्धस्वावकाशः प्रथमगुरुकृपा गृह्यमाणः कदाचित् मुक्तैश्वर्यान्तसम्पन्निधिरपि भविता कश्चिदित्थं विपश्चित्. श्रुतिपथविपरीतं क्ष्वेलकल्पं श्रुतौ च प्रकृतिपुरुषभोगप्रापकांशो न पत्यः. तदिकविबुधगुप्तं मृत्युभीता विचिन्वन्त्युपनिषदमृताब्देः उत्तमं सारमार्याः. शाकानामुपरिस्थितेन मनुना मूलेन लब्धात्मकः सत्ताहेतु सकृज्जपेन सकलं कालं द्वयेन क्षिपन्. वेदोत्तंसविहारसारथिदया गुम्बेन विस्रम्भितः तारज्ञो यदि कश्चिदस्ति भुवने नातः स यूतस्य नः. आधेयत्वप्रभृतिनियमैरादिकर्तुः शरीरम् सत्तास्तेम प्रयतनफलेष्वेददायत्तमेतत्. विश्वं पश्यन्निति भगवति व्यापकादर्शदृष्टे गम्भीराणामकृतगिरां गाहते चित्तवृत्तिम्. यद्येतं यति सार्वभौमकथितं विद्यादविद्यातमः प्रत्यूषं प्रतितन्त्रमन्तिमयुगे कश्चिद्विपश्चित्तमः. तत्रैकत्र जटित्युपैति विलयं तत्तन्मतस्थापना हेवाकप्रतमानहेतुककथा कल्लोलकोलाहलः. आदौ प्राप्यं परममनघं प्राप्तृरूपं च मादौ इष्टोपायं त्वयन नमसोरीप्सितार्थं चतुर्थ्यां. तद्व्याघातं मम कृति गिरिव्यञ्जयन्तं मनुन्तं तत्प्रायं च द्वयमपि विदन् सम्मतः सर्वभेदी. प्राप्यं ब्रह्म समस्तशेषि परमं प्राप्ताहमस्योचितः. प्राप्तिर्दाय धनक्रमाधिक मम प्राप्ता स्वतः सूरिवत्. अन्तैनामतिवृत्तवानहमहं मत्या विमत्याश्रयः. सेतुः सम्प्रति शेषि दम्पति भरन्यासस्तु मे शिष्यते. प्रकृत्यात्मभ्रान्तिर्गलति चिदचिल्लक्षणधिया तथा जीवेशैक्यप्रभृतिकलहस्तद्विभजनात्. अतो भोक्ता भोग्यं तदुपयनियन्तेति निगमैः विभक्तं नस्तत्त्वत्रयमुपदिशन्त्यक्षतधियः. आवापोद्वापतस्युः कतिकतिकविधीचित्रवत्तत्तदर्थेषु
आनन्त्यादस्ति नास्त्योः अनवधि कुहनायुक्तिकान्ताः कृतान्ताः तत्त्वालोकस्तु लोक्तुम् प्रभवति सहसा निःसमस्तान् समस्तान् पुंस्त्वे तत्त्वेन दृष्टे पुनरपि न खलु प्राणितास्तानुतादिः आत्मैक्यम् देवतैक्यम् त्रिकसमधिकतातुल्यतैक्यम् त्रयाणाम् अन्यत्रैश्वर्यमित्याद्यनिपुणफनितीः आद्रियन्ते न सन्तः त्रय्यन्तैः एककण्ठैः तदनुगुणमनुव्यासमुख्योक्तिभिश्च श्रीमान्नारायणो नः पतिरखिलतनुः मुक्तिदो मुक्तभोग्यः जनपदभुवनादिस्थानचैत्रासनस्तेषु अनुगतनिजवार्तम् नश्वरेष्वीश्वरेषु परिचितनिगमान्तः पश्यति श्रीसहायम् जगति गतिमविद्यादन्तुरे जन्तुरेकः कालावर्तान् प्रकृतिविकृतिः कामभोगेषु दोषान् ज्वालागर्तप्रतिमदुरितोदर्कदुःखानुभूतिम् याता तथ्यम् स्वपरनियतम् यच्च दिव्यम् पदम् तत् काराकल्पम् वपुरपि विदन् कस्ति तिक्षेतबन्धम् विषमधु बहिष्कुर्वन् धीरो बहिर्विषयात्मकम् परिमितरसस्वात्मप्राप्तिप्रयासपराङ्मुखः निरवधि महानन्द ब्रह्मानुभूति कुतूहली जगति भविता दैवात् कश्चिद्विहासित संस्कृतिः मुमुक्षुत्वे तुल्ये सति च मधुविद्यादिषु यथा विवस्था संसिद्ध्यत् कृतिविशेषेण विदुषाम् विकल्प्येतन्यासे स्थितिरितरविद्यासु च तथा नियत्या वैयात्यम् नियमयितुमेवम् प्रभवति प्रपन्नादन्येषाम् न दिशति मुकुन्दो निजपदम् प्रपन्नश्च द्वेधा सुचरितपरीपाकभिदया विलम्बेन प्राप्तिर्भजनसुखमेकस्य विपुलम् परस्यासु प्राप्तिः परिमितरसा जीवितदशा उपायस्वप्राप्तेरुपनिषदधीतः स भगवान् प्रसत्यै तस्योक्ते प्रबदननिदिध्यासनगति तदारोहः पुंसः सुकृतपरिपाकेन महता निदानम् तत्रापि स्वयमखिल निर्माणनिपुणः कर्मज्ञानमुपासनम् च शरणव्रज्येति चावस्थितान् सन्मार्गानपवर्गसाधनविधौ सद्वारकाद्वारकान् एकदद्वयाकृतियोगसम्भृतपृथग्भावानुभावानि महान् सम्यक् प्रेक्ष्य शरण्यसारथि गिरामन्ते रमन्ते बुधाः अर्थित्वेन समर्थता त्रिकतनुः सम्पिण्डितादिक्रिया सा चाष्टाङ्गषडङ्गयोगनियतावस्था व्यवस्थापिता शौतिः सर्वशरण्यता भगवतः स्मृत्यापि सत्यापिता सत्यादिष्विवनैगमेष्वधिकृतिः सर्वास्पदे सत्पथे भक्त्यादौ शक्त्यभावः प्रमितिरहितता शास्त्रतः पर्युदासः कालक्षेपाक्षमत्वम् त्विति नियतिवशात् आपतद्भिश्चतुर्भिः एकदद्वित्र्यादियोगव्यतिविदुरनिजाधिक्रिया संश्रयन्ते सन्तः श्रीसंस्वतन्त्रप्रपतनविधिना मुक्तये निर्विशङ्काः इयानित्तम् भूतः सकृतयमवश्यम् भवनवान् दया दिव्याम्बोधौ जगदखिलमन्तर्यमयति भवद्वंसोद्युक्ते भगवति भरन्यासवपुषः प्रपत्तेरादिष्टः परिकरविशेषश्रुतिमुखैः प्रख्यातः पञ्चशाङ्गः सकृति भगवच्चासनैरेष योगः तत्र द्वाभ्यामपायाद्विरतिरनितरोपायतैकेन बोध्या एकेन स्वान्तदार्ढ्यम् निजभरविषयेन्येन तत्साध्यतेच्छा तत्त्वज्ञानप्रयुक्तात्विह सपरिकरे तादधीन्यादिबुद्धिः अभीष्टे दुस्सादे स्वत इतरतो वा क्वचन तत् भरन्यासं याञ्छ्नान्वितमभिवदन्ति प्रपदनम् इतः पश्चादस्मद्यतननिरपेक्षेण भवता समर्थ्यो सावर्तस्त्वितिमतिविशेषम् तदविदुः युग्यस्यन्दनसार्तिक्रमवति त्रय्यन्तसन्दर्शिते तत्त्वानाम् त्रितये यथार्हविविधव्यापारसन्तानिनि हेतुत्वम् त्रिषु कर्तृभाववुभयो स्वाधीनतैकत्र तत् स्वामि स्वीकृत यद्भरोऽयमरसस्तत्र स्वयम् निर्भरः समर्थे सर्वज्ञे सहज सुकृति स्वीकृतभरे यदर्थम् कर्तव्यम् न पुनरिह यत्किञ्चिदपि नः नियच्छन्तस्तस्मिन् निरुपरि महानन्दजलधौ कृतार्थे कुर्मस्वम् कृपणमपि कैङ्कर्यधनिनः भगवति हरौ पारम् गन्तुम् वरन्यसनम् कृतम् परिमितसुखप्राप्ते कृत्यम् प्रहीणमकृत्यवत् भवति च वपुर्वृत्तिः पूर्वम् कृतैर्नियतक्रमा
परमिह विभोराज्ञा सेतुर्बुधैरनुपाल्यते स्वरूपोपायार्तेष्वविततनिविष्टः स्थिरमतेः स्वनिष्ठाभिज्ञानम् सुभगमपवर्गादुपनतात् प्रथिम्नायस्यादौ प्रभवति विनीतस्तगयितुम् गभीरान् दुष्पूरान् गगनमहतश्छिद्रनिवहान् स्वापोद्बोधव्यतिकरनिभे भोगमोक्षान्तराळे कालम् कश्चिज्जगति विधिना केनचित् स्थाप्यमानाः तत्त्वोपाय प्रभृतिविषये स्वामि दत्ताम् स्वनिष्ठाम् शेषाम् कृत्वा शिरसि कृतिनः शेषमायुर्नयन्ति सन्तोषार्थम् विमृशति मुहुः सद्भिरध्यात्मविद्याम् नित्यम् ब्रूते निशमयति च स्वादु सुव्याहतानि अङ्गीकुर्वन्ननघललिताम् वृत्तिमादेहपातात् दृष्टादृष्टस्वभरविगमे दत्तदृष्टिः प्रपन्नः प्रणयिनमिव प्राप्तम् पश्चात्त्रिया स्वसमन्वितम् महति मुहुरामृष्टे दृष्ट्वा मनोमणिदर्पणे प्रपदनधनाः सन्तः शुद्धैः प्रभुम् परिभुञ्जते प्रसृमरमहामोदस्मेरप्रसूनसमैः क्रमैः स्वतन्त्रस्वामित्वात् स्वभगुमतिपात्रेषु नियतम् श्रियः कान्तो देवः स खलु विनियुङ्क्ते चितचिदौ यथा लोकाम्नायम् यतिपतिमुखैराहितधियाम् ततो नः कैङ्कर्यम् तदभिमतपर्यन्तमभवत् नातेन स्तृणमन्यदन्यदपि वा तन्नाभिनाळीकिनी नाळीकस्पृहनीयसौरभमुचा वाचा न याचामहे शुद्धानाम् तु लभेमहि स्थिरधियाम् शुद्धान्तसिद्धान्तिनाम् मुक्तैश्वर्यदिनप्रभातसमया सत्यम् प्रसत्यम् मुहुः मुकुन्दे निक्षिप्य स्वभरमनघो मुक्तवदसौ स्वतन्त्राज्ञा सिद्धाम् स्वयमविदित स्वामि हृदयः परित्यागे सद्यस्वपरविविधानर्थजननात् अलङ्घ्या मामोक्षादनुसरति शास्त्रीयसरणिम् श्रुतिस्मृत्याचारे स्वमतिगतिभिः शुद्धमनसाम् सुसङ्कल्पैर्धर्म्यैः कुलचरणदेशादिसमयैः नियोगैर्योग्यानाम् नियमेतुरादेरभिमतम् निमित्तस्वप्नाद्यैरपि निपुणमन्विच्छति बुधः स्वच्छस्वातु सदा वदात शुभगाम् दैवादयम् देहभृत् मालिन्यप्रसमाय माधवदया मन्दाकिनीम् विन्दति यद्यप्येवमसावसारविषयः श्रोतः प्रसूतैः पुनः पङ्कैरेव कलङ्कयन् निजतनुम् प्राज्ञैर्न संश्लिष्यते प्रारब्धेतरपूर्वपापमखिलम् प्रामादिकञ्चोत्तरम् न्यासेन क्षपयन्ननभ्युपगत प्रारब्धकण्डञ्चनः धीपूर्वोत्तरपाप्पनाम जननान् जातेऽपि तन्निष्कृतेः कौटिल्ये सति शिक्षयाभ्यनगयन् रोढीकरोति प्रभुः यत्रैकाग्र्यम् भवति भगवत्पादसेवार्चनादेः यत्रैकान्त्यव्यवसितधियो यस्य कस्यापि लाभः वासस्थानम् तदिह कृतिनाम् भाति वैकुण्ठकल्पम् प्रायो देशा मुनिविरुदिताः प्रायिकौचित्यवन्तः साकाशीति न चाकशीति भुवि सा योध्येति नाध्यास्यते सावन्तीति न कल्मषादवति सा काञ्चीति नोदञ्चति दत्ते सा मधुरेति नोत्तमधुराम् नान्यापि मान्या पुरी या वैकुण्ठकथा सुधारसभुजाम् रोचेत नो चेतसे मनसि करणग्रामम् प्राणे मनः पुरुषे च तम् जटिति घटयन् भूतेष्वेनम् परे च तमात्मनि स्वविदविदुषोरित्तम् साधारणे सरणेर्मुखे नयति परतो नाडी भेदैर्यतोचितमीश्वरः दहरकुहरे देवस्तिष्ठन्निषद्वरदीर्घिका निपतित निजापत्यादित्सावतीर्न पितृक्रमात् धमनिमिहनस्तस्मिन् काले स एव शताधिकाम् अकृतकपुरः प्रस्थानार्थम् प्रवेशयति प्रभुः ज्वलनदिवसज्योत्स्ना पक्षोत्तरायनवत्सरान् पवनतपनप्रालेयांसून् क्रमादचरद्युतिम् जलधरपतिम् देवाधीशम् प्रजापतिमागतः तरति विरजाम् दूरे वाचस्ततः परमद्भुतम् पितृपथघटीयन्त्रारोहावरोह परिभ्रमैः निरय पदवी यातायात क्रमैश्च निरन्तरैः अधिगत परिश्रान्तीनाज्ञाधरैरतिवाह्यनः सुखेति निजच्छायादायी स्वयं हरिचन्दनः वितमसि पदे लक्ष्मीकान्तम् विचित्रविभूतिकम् सचिवगमितः सम्पद्याभिर्भवत् सहजाकृतिः
स्फुटतत पृथक् सिद्धिः सिद्ध्यद्गुणाष्टक तत्फलो भजति परमं साम्यं भोगे निवृत्ति कथोज्जितम् अविश्रान्त श्रद्धा सत कलह कल्लोल कलुषाः ममाविर्भूयासुर्मनसि मुनिसिद्धादि सुलभाः मधुक्षीरन्याय स्वगुण विभवाः सज्जनकनन् महानन्द ब्रह्मानुभव परिवाहा भगुविदाः सन्दृष्टः सारवाग्वित् स्वपरनिशितधीः सङ्गजिह्नैक संस्थः स्पष्टोपायोति खिन्नः सपरिकरभरन्यास निष्पन्नकृत्यः स्वावस्थार्हं सपर्या विधिमिह नियतं व्यागसं क्वापि बिभ्रत् निर्मुक्तस्थूलसूक्ष्मः प्रकृतिरनुभवत्यच्युतं नित्यमेकः युगपदगिलं प्रत्यक्षेण स्वतः सततं विदन् निरवधिदया दिव्यो धन्वानशक्य विवर्जितः जलति सुतया सार्धं देवो जगत्परिपालयन् परमपुरुषः सिद्धोपायः प्रतिष्ठभरः सताम् विश्राम्यद्भिरुपर्युपर्यपि दिवानक्तं बहिर्दर्शनैः अस्मद्देशिकसम्प्रदायरहितैः अध्यापि नालक्षितः स्वप्राप्ते स्वयमेव साधनतया जोगुष्यमाणः श्रुतौ सत्त्वस्थेषु भजेत सन्निधिमसौ शान्तावधिस्सेवधिः यथाधिकरणं प्रभुर्यजनदान होमार्चना भरन्यसन भावना प्रभृतिभिः समाराधितः फलं दिशति देहिनामिति हि सम्प्रदाय स्थितिः श्रुतिस्मृति गुरूक्तिभिर्नयवतीभिराभातिनः तत्तद्धैतुकहेतुके कृतधियस्तर्केन्द्रजालक्रमे बिभ्राणाः कतकप्रधानगणने निष्ठां कनिष्ठाश्रयाम् अध्यात्मश्रुतिसम्प्रदायकतकैरद्धा विशुद्धाशयाः सिद्धोपायवशीक्रियामिति हि नः साध्यां समध्यापयन् स्वरूपं यद्यादृग्गुणविभवलीलादि च विभोः तदाज्ञासेतुश्च श्रुतिभिरवसेयं तदखिलम् तथा तद्भक्तानां तदुपसदनादेश्च महिमा यथाधीतं सद्भिर्यधिपतिमुखैः अध्यवसितः चातुर्वर्ण्यचतुर्विधाश्रममुखे भेदे यथावस्थिते वृत्तन्तन्नियतं गुणानुगुणया वृत्त्या विशिष्टं श्रिताः त्यागोपप्लव नित्यधूरशरणव्रज्या विधौ कोविदाः चिन्तामभ्युपगन्तुमन्तिमयुगेऽप्येकान्तिनः सन्ति नः शिलादे स्त्रीत्वादिर्विपरिणतिरस्तद्भुतमिदम् ततोऽप्येतश्चित्रं यदुतदहनस्यैव हिमता तृणस्यैवास्त्रत्वं रिपुषु निहतेरेव हि तथा पदत्रेणैवेह त्रिभुवनपरित्राणमिति च रागद्वेषमदादिकैरिह महारक्षोभिरक्षोभिते नित्ये रक्षितरिस्थिते निजभरन्यासाभिधानं तपः यत्कक्षीकृतमत्स्यशेतविविधान् धर्मानधर्मद्रुहः तद्भूमार्णबले सवर्णनमपि प्राचान्न वाचां पदम् तारं पूर्वं तदनुहृदयं तच्च नारायणायेति आम्नायोक्तं पदमभयतां सार्थमाचार्यदत्तम् अङ्गीकुर्वन्नलसमनसाम् आत्मरक्षाभरन्नः क्षिप्रं देव क्षिपतु निखिलान् किङ्करैश्वर्यविघ्नान् कल्याणमावहतु कार्तयुगं स्वधर्मं प्रख्यापयन् प्रणिहितेषु नरादिकेषु आद्यं ह्यमभ्यधिगतो रतमष्टचक्रम् बन्धुः सतां बदरिकाश्रमतापसो नः यदन्तस्तम् अशेषेण वाङ्मयं वेदवैदिकम् तस्मै व्यापकमुख्याय मन्त्राय महते नमः इह मूलमन्त्रसंवृतमर्थमशेषेण कश्चिदनुभवति स्फटिकतलनिहितनिधिमिव देशिकदत्तेन चक्षुषा जन्तुः इत्थं सङ्घटितः पदैस्त्रिभिरसावेकद्विपञ्चाक्षरैः अर्थैस्तत्त्वहितप्रयोजनमयैरध्यात्मसारैस्त्रिभिः आद्यस्त्रयक्षरभेदसूतिरजगस्थूलादिवृत्तित्रयः दैगुण्यप्रसमं प्रयच्छति सतां त्रय्यन्तसारो मनुः आकर्णितो वितनुते कृतकृत्यकक्ष्याम् आम्रेडितो दिशति यश्च कृतार्थभावम् प्रत्यूषतां भजति संश्रुतिकालरात्रेः पद्मासहाय शरणागतिमन्त्र एषः न वेदान्ताच्छास्त्रं न मधुमतनात् तत्त्वमधिकम् न तद्भक्तात् तीर्थं न तदभिमतात् सात्विकपदम् न सत्त्वादारोग्यं न बुधभजनात् बोधजनकम् न मुक्तैः सौख्यं न द्वयवचनतः क्षेमकरणम्
य उपनिषदामन्ते यस्मादनन्तदयाम्बुधेः त्रुटितजनता शोकश्लोकस्वयं समजायत तमिह विधिना कृष्णं धर्मं प्रपद्य सनातनम् शमितदुरिता शङ्कातङ्कत्यजः सुखमास्महे दुर्विज्ञानैर्नियमगहनैर्दूरविश्रान्तिदेशैः बालानर्हैर्बहुविरयनैः शोचतां न सुपन्ताः निष्प्रत्यूहं निजपदमसौ नेदु कामस्वभूम्ना सत्पाथेयं किमपि विदधे सारथिः सर्वनेथा व्यासाम्नाय पयोधिकौस्तुभनिभं हृद्यं हरेरुत्तमम् श्लोकं केचन लोकवेदपदवी विश्वासितार्थं विदुः येषामुत्तिषु मुक्तिसौधविशिका सोपानपङ्क्तिष्वमी वैशम्पायनसौनकप्रभृतयः श्रेष्ठाः शिरः कम्पिनः अधिजिगमिषुराद्यं धाम दिव्यं त्रिधाम्नः श्रुतविविधपरीक्षा शोधिते क्वापि पात्रे अनघगुणदशायाम् आहितस्नेहमार्यः प्रतिशति निरपायं सम्प्रदायप्रदीपम् निरवधिदया दिव्योदन्वत्तरङ्गनिरङ्कुशैः नियमयति यः शिष्यान् शिक्षाक्रमैर्गुणसङ्क्रमैः अचरमगुरोराज्ञा पारम्परी परवानसौ न परमिगतास्तल्लक्षेण स्वमप्यभिरक्षति अशिथिलगुरुभक्तिस्तत्प्रशंसादिशीलः प्रचुरबहुमतिस्तद्वस्तु वास्त्वादिकेऽपि गुणवति विनियोक्तुम् गोपयन् सम्प्रदायम् कृतविदनकवृत्तिः किन्न विन्देन्निदानम् अध्यासीन तुरङ्गवक्त्रविलसज्जिह्वाग्रसिंहासनात् आचार्यादिह देवतां समधिकामन्यान्न मन्यामहे यस्यासौ भजते कदाचिदजगद्भूमा स्वयं भूमिकाम् मग्नानां भविनां भवार्णवसमुत्थाराय नारायणः करबदरितविश्वः कश्चिदाचार्यदृष्ट्या मुषितनिखिलमोहो मूलमन्त्रादिभोगः सगुणविषयसिद्धौ सम्प्रदायं प्रयच्छन् सुचरितसलहारी सूरिबृन्दाभिनन्द्यः इति यतिराजमहानस परिमलपरिवाहवासितां पिबत विबुधपरिषन्निषेव्यां वेदान्तोदयन सम्प्रदायसुधाम् कलकण्ठघनास्वाद्ये कामस्यास्त्रे निजाङ्कुरे निम्बवृत्तिविरुद्गीर्णेन चूतः परितप्यते निर्विष्टम्यति सार्वभौमवचसाम् आवृत्तिभिर्यौवनम् निर्धूतेतरपारतन्त्रे निरया नीताः सुखं वासराः अङ्गीकृत्य सतां प्रसत्तिमसतां गर्वोऽपि निर्वापितः शेषायुष्यपि शेषिदम्पति दया दीक्षामुदीक्षामहे निर्विष्टम्यति सार्वभौमवचसाम् आवृत्तिभिर्यौवनम् निर्धूतेतरपारतन्त्रे निरया नीताः सुखं वासराः अङ्गीकृत्य सतां प्रसत्तिमसतां गर्वोऽपि निर्वापितः शेषायुष्यपि शेषिदम्पति दया दीक्षामुदीक्षामहे आस्तिक्यवान्निशितबुद्धिरनभ्यसूयुः सत्सम्प्रदाय परिशुद्धमनाः सधर्ति सङ्केतभीतिरहितः सदृणेष्वशक्तः सद्वर्तनीमनुविधास्यति शाश्वतिहिन्नः रहस्यत्रयसारोऽयं वेङ्कटेशविपश्चिता शरण्यदम्पतिविदां सम्मतः समगृह्यत रहस्यत्रयसारोऽयं वेङ्कटेशविपश्चिता शरण्यदम्पतिविदां सम्मतः समगृह्यत कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीमते निगमान्तमहादेशिकाय नमः।